ओम श्री गुरुभ्यो नमः। ओम नमः पाणिनीकाध्यायन पतंजलिभ्यः शब्द विद्या संप्रदाय कर्तृभ्यो महद्भ्यो गुरुभ्यः। वाक्यकारं वररुचिं भाष्यकारं पतंजलिं पाणिनिं सूत्रकारं च प्रणतोस्मि मुनित्रयम्। ऑनलाइन इत्याख्य कक्षायां भवतां सर्वेषां स्वागतं व्याहरामि। अहं डॉक्टर यदुवीर स्वरूप शास्त्री कामेश्वर सिंह दरभंगा संस्कृत विश्वविद्यालयस्थे स्नातकोत्तर व्याकरण विभागे सहायक प्राचार्य पदे कार्यं विदधानो वर्ते। नव्य व्याकरणाचार्य प्रथम षाड्मासिक पाठ्यक्रमे पाणिनी व्याकरण तत्व प्रदीपः इत्यभिधानको ग्रंथ स्वीकृतो विद्यते। तद्ग्रंथे घटकतया प्रविष्टम् उच्चारणार्थत्व विचारः इतीमम् अंशम् अधिकृत्य यथा ग्रंथं व्याख्यातुम् उपस्थितोऽस्मि। अत्र उच्चारणार्थत्व विचारक्रमे मुख्याः पाठ्यांशाः इमे सन्ति। तत्र उच्चारणार्थत्व विचारः इत्यत्र उच्चारणार्थत्वं नाम किम् इति अधिकृत्य कानिचित् उच्चारणार्थस्य लक्षणानि प्रोक्तानि। तत्र चत्वारि लक्षणानि प्रोक्तानि। तेषु चतुर्षु लक्षणेषु चर्मं लक्षणम् एव सिद्धान्तितम् अस्ति। ततः प्राक् यानि त्रीणि लक्षणानि तानि न सिद्धान्तितानि। तत्र उच्चारणार्थत्वस्य प्रथमं लक्षणं स्वासमभिव्याहृत वर्णोच्चारण सहायभूतत्वम् उच्चारणार्थत्वम् इत्युक्तम्। अस्मिन् लक्षणे दोषं प्रदाय द्वितीयं लक्षणं प्रोक्तं श्वासमभिव्याहृत वर्णोच्चारण सौकर्यार्थकत्वम् उच्चारणार्थत्वम् इति। अस्मिन्नपि लक्षणे दोषं प्रदाय तृतीयं लक्षणं प्रोक्तं श्वासमभिव्याहृत वर्णोच्चारण सौकर्यमात्रार्थकत्वम् उच्चारणार्थत्वम्। अत्रापि दोषं दत्वा सिद्धान्तितं लक्षणं प्रोक्तं यस्य वर्णस्य उच्चारणे बोधे न कश्चित् विशेषः सः वर्णः उच्चारणार्थः उच्यते इत्युक्तमस्ति। इदानीं क्रमेण ग्रंथकारस्य महावैयाकरण दीनबंधु झा महाभागस्य अभिप्रायं क्रमेण समुपस्थापयामि। तत्र श्रीमता भट्टोजी दीक्षितेन सिद्धान्तकौमुद्याः संज्ञाप्रकरणे 14 सूत्राणाम् उपस्थापनानन्तरं हकारादिष्वकार उच्चारणार्थः इत्युक्तम्। ततः परम् अन्यत्र बहुत्रापि उच्चारणार्थः इति व्यवहारः शाब्दिकैः कृतो दृश्यते। प्रौढमनोरमायां भट्टोजी दीक्षितेन दिव औत् इति सूत्रेपि औतस्तकारः उच्चारणार्थः इत्युक्तम्। तर्हि इयं खलु स्वाभाविकी जिज्ञासा भवति यत् किं नाम उच्चारणार्थत्वम्। व्याकरणशास्त्रे उच्चारणार्थत्वं पारिभाषिकमस्ति। अतः तत्पारिभाषिकस्य स्वरूपं किम् इति अवश्यम् अस्माभिः ज्ञेयं भवति। तर्हि शब्दमर्यादया यः अर्थः उच्चारणार्थः इत्यस्मात् लब्धो भवति सः अत्र न स्वीकर्तुं शक्यते। कः स च अर्थः इति चेत् उच्चारणम् एव अर्थः प्रयोजनं यस्य सः उच्चारणार्थः इति व्युत्पत्त्या यः अर्थः लब्धः
अनेन अर्थेन इदं लब्धं भवति यत् उच्चारणम् एव फलं तद् उच्चारणार्थम् इति यदि उच्यते तदा स्वीकर्तुं न शक्यते। यतोहि उच्चारणम् एव फलं भवितुं नार्हति, वक्तुं न शक्यते। यतोहि फलं सर्वदा पृथक् एव भवति। यथा व्याकरणशास्त्रे वृद्धि इति संज्ञा क्रियते, तर्हि वृद्धि संज्ञाकरणेन फलम् अन्यत्र संज्ञिनां बोधो भवति। संज्ञिनाः बुध्यन्ते, अतः वृद्धिसंज्ञाकरणस्य फलं संज्ञिनां बोधः। तर्हि तत्र फलस्य पार्थक्येन दर्शनात् प्रकृतेपि उच्चारणार्थः यः वर्णः तस्य प्रयोजनम् उच्चारणमेव इति वक्तुं न शक्यते। अर्थात् उच्चारणम् एव फलम् इति वक्तुं न शक्यते। अत्र प्रसंगे एकं दृष्टान्तं दातुम् इच्छामि। व्याकरणशास्त्रे अनेकान्ताः अनुबन्धाः एकान्ताः अनुबन्धाः इति पक्षद्वयं स्वीकृतं वर्तते। तत्र अनेकान्ताः अनुबन्धाः इति पक्षे उपदेशे अजनुनासिक इत्यस्मिन् सूत्रे उपदेशग्रहणस्य किं फलम् इति पृष्टम्। तादृशं प्रश्नं कृत्वा अभ्र अटितः इत्यत्र आदितश्च इत्यनेन सूत्रेण इडागम प्रतिषेध अभाव फलं प्रतिपादितमस्ति। तत्कथम् अभ्र अटितः अस्याम् अवस्थायाम् उपसर्गस्य आङ्गः स्थाने आङ्गोनुनासिकश्छन्दसि इत्यनेन सूत्रेण तत्र आनुनासिकधर्मविशिष्टः आङ् इत्यादेशः आ इत्यादेशः प्रवर्तते। तर्हि अभ्र अटितः इति जायते। इदानीम् उपदेशे अजनुनासिक इत्यस्मिन् सूत्रे यदि उपदेशपदं न दीयते तर्हि उपदेशस्य अनुपदेशस्य उभयविधवर्णस्य अनुनासिकधर्मविशिष्टस्य इत्वापत्तिः आयाति। तेन किं तर्हि लोपः भविष्यति इति दोषः इति फलं तथा तत्र न स्वीकृतम्। अर्थात् अभ्र अटितः इत्यत्र अनुनासिकधर्मविशिष्टस्य अकारस्य सूत्रे उपदेशपदाभावे इत्संज्ञया लोपापत्ति इति यद् फलं प्रोक्तं तन्न स्वीकृतम्। अन्यदेव फलं तत्र प्रतिपादितम्, अर्थात् अभावः फलं न भवति। तर्हि किं फलं तत्र? आदितश्च स्वासमीपे उच्चारिते अनुबन्धे स्वानिरूपितम् अवयवत्वं बोध्यते इति धिया अट् धातोः स्वसमीपे उच्चरितत्वात् आङ्गः अवयवत्वबोधनात् तत्र इत्वात् आदितश्च इत्यनेन इडागमनिषेधः स्यात्। अतः इडागमनिषेधाभावार्थं सूत्रे उपदेशपदं देयम्। उपदेशपदप्रदानेन अभ्र अटितः इत्यत्र यः आकारः असौ न उपदेशः अपितु असौ उद्देश्यः। एवञ्च अनेन किं ज्ञातं भवति? अर्थात् फलम् अन्यत्रेव भवति। यत् उपदेशपदमेव तत्र तदेव फलम्, उपदेशार्थम् एव फलम् इति वक्तुं न शक्यते। तथा प्रकृतेपि उच्चारणम् एव अर्थः प्रयोजनं येषां वर्णानां ते उच्चारणार्थः, अर्थात् उच्चारणमेव फलम् उच्चारणम् एव प्रयोजनम् इति वक्तुं न शक्यते। तर्हि किं नाम उच्चारणार्थत्वम् इति आपतति। तत्र महावैयाकरणदीनबन्धुझा महाभागेन प्रथमं लक्षणम् इत्थं प्रोक्तं। श्वासमभिव्याहृतवर्णोच्चारण सहायभूतत्वम् उच्चारणार्थत्वम्। इदानीम् अस्य समन्वयं पश्यामः। यस्य वर्णस्य उच्चारणार्थत्वं चिकीर्षितं
तस्य वर्णस्य स्वपदेन अत्र ग्रहणं कर्तव्यं। यथा औतस्तकारः उच्चारणार्थः इत्यत्र समन्वयं पश्यामः। स्वम् इत्युक्ते उच्चारणार्थत्वेन अभिमतः वर्णः तकारः, स्वम् इत्युक्ते तकारः। तत्समभिव्याहृतवर्णः औकारः, तद उच्चारणे सहायभूतत्वं कुत्र अस्ति? तकारे अस्ति, अतः तकारस्य उच्चारणार्थत्वं स्वीकृतम्। हकारादिष्वकार उच्चारणार्थः, तत्रापि समन्वयं पश्यामः। हकारादिष्व अकारः उच्चारणार्थः, अतः उच्चारणार्थत्वेन अभिमतः वर्णः अकारः स्वपदेन गृह्यते। स्वम् अकारः, तत्समभिव्याहृतवर्णः हकारादयः। एवं च तद उच्चारणे सहायभूतत्वं कुत्र अस्ति? अकारे अस्ति, अतः असौ अकारः उच्चारणार्थः। एवं च स्वासमभिव्याहृतवर्णोच्चारण सहायभूतत्वम् उच्चारणार्थत्वम् इति स्वीकृतम्। परं पश्यन्तु, एतादृशलक्षण स्वीक्रियमाणे औतस्तकारः उच्चारणार्थः, तत्र वस्तुतः पश्यन्तु, हकारादिष्वकारः उच्चारणार्थः, तस्मिन् अकारे हकार उच्चारणे सहायभूतत्वं वर्तते। यतोहि भगवता भाष्यकारेण प्रोक्तमस्ति, न हि पुनरन्तरेण अचां व्यञ्जनस्य उच्चारणमपि भवति, अर्थात् व्यञ्जनस्य उच्चारणम् अज्भिर्विना न भवति। तस्मात् तत्र अवश्यं सहायभूतत्वम् अज्वर्णेषु आयाति। परन्तु स्वरवर्णस्य औकारस्य उच्चारणे व्यञ्जनस्य साहाय्यं न कदापि अपेक्षितमस्ति। अतः औतस्तकारः सहायभूतः इति वक्तुं न शक्यते। कुतः? औकारस्य उच्चारणे तकारस्य साहाय्यम् अनपेक्षणात् श्वासमभिव्याहृतवर्णोच्चारणसहायभूतत्वम् इति लक्षणस्य समन्वयः अस्मिन् तकारे न भवति। तस्मात् कथं कीदृशं च लक्षणं वक्तव्यं यच्च लक्षणम् अस्मिन्नपि गच्छेत्। अतः द्वितीयं लक्षणं ग्रन्थकृता प्रोच्यते, श्वासमभिव्याहृतवर्णोच्चारण सौकर्यार्थत्वम् उच्चारणार्थत्वम्। इदानीम् उच्यते श्वासमभिव्याहृतवर्णोच्चारण सौकर्यार्थत्वम् उच्चारणार्थत्वम्। सहायभूतत्वं नास्ति। इदानीं केवलं सौकर्यार्थमेव यः वर्णः उच्चार्यते सः एव उच्चारणार्थः इति उच्यते। इदानीं पश्यन्तु, औतस्तकारः स च सौकर्यप्रतिपादकः अस्ति। सहायभूतत्वं तस्मिन् नास्ति, किन्तु सौकर्यं नाम सुखेन उच्चारणम्। औ इति उच्चारणे तावत् अयं तकारः सौकर्यं प्रददाति। अतः स्वं तकारः तत्समभिव्याहृतवर्णः औकारः, तद् उच्चारणे सौकर्यार्थकत्वं कुत्र अस्ति? तकारे अस्ति इति कृत्वा अयम् औतस्तकारः उच्चारणार्थः। एवमेव हकारादिष्वकारः उच्चारणार्थः, तत्रापि एतस्य लक्षणस्य समन्वयः सुकरतया भवत्येव। किन्तु एतादृशलक्षणे स्वीक्रियमाणेपि अन्यत्र एकस्मिन् स्थले क्लेशः आयाति। अर्थात् इदानीं कीदृशं लक्षणम् अस्माभिः परिगृहीतं? श्वासमभिव्याहृतवर्णोच्चारणसौकर्यार्थत्वं। तर्हि सनः अकारे अपि सकारनकारयोः सौकर्यार्थत्वम् अकारे अस्ति। तस्य अकारस्यापि उच्चारणार्थत्वम् आपतति, यतोहि लक्षणं तत्रापि गच्छति। स्वं सनघटकीभूता अकारः, तत्समभिव्याहृतौ वर्णौ सकार नकारौ, तद उच्चारणे सौकर्यार्थत्वं कुत्र अस्ति? अकारे। अतः सोऽपि अकारः इदानीम् उच्चारणार्थः
लक्षणानुरोधेन जायेत तस्मात् सोपि उच्चारणार्थः स्यात्। स च अकारः न उच्चारणार्थः। यदि स च अकारः अपि उच्चारणार्थः अङ्गीक्रियते तर्हि प्रतिशिषति इति प्रति उपसर्गपूर्वकस्य इणगतौ धातोः सन्नन्ते प्रतिशिषति इति यदि रूपमस्ति तस्य रूपस्य सिद्धिर्न भविष्यति। कुतः न भविष्यति? पश्यन्तु, प्रति उपसर्गपूर्वकात् इणगतौ धातोः सन प्रत्यये तत्र सनः यदि अकारस्य उच्चारणार्थत्वं स्वीक्रियेत तर्हि अजादेर द्वितीयस्य इणगतौ धातुः अजादी भवति। संज्ञगो इत्यनेन सूत्रेण अजादेः द्वितीयस्य अज्वर्णस्य अर्थात् समात्रस्य द्वित्वं न स्यात्। अतः तत्र अवश्यम् अयम् अकारः उच्चारणार्थः न इति अवश्यं स्वीकर्तव्यम्। अन्यथा कस्य द्वित्वं स्यात्? इस् इत्यस्य द्वित्वं स्यात्। अकाररहितस्य इस् इत्यस्य द्वित्वं स्यात्। तथा च इष्टं रूपं न स्यात्। अतः सनः अकारः न उच्चारणार्थः। किन्तु इदं लक्षणं तत्र अतिव्याप्तमस्ति। अतः अतिव्याप्तिवारणाय किञ्चित् इतोपि लक्षणे परिष्कारः क्रियते। स्वासमभिव्याहृतवर्णोच्चारण सौकर्यमात्रार्थकत्वं मात्रपदस्य तत्र निवेशः विधीयते। सौकर्यमात्रार्थकत्वं यस्मिन् असौ वर्णः उच्चारणार्थः स्वीक्रियते। इदानीं पश्यन्तु, सनः अकारस्य सौकर्यमात्रार्थकत्वं नास्ति। अर्थात स्वासमभिव्याहृतयौ द्वौ वर्णौ सकार नकारौ तयोदयो वर्णयो उच्चारणे सौकर्यमात्रार्थकत्वं नास्ति, अपितु अकारस्य अन्यत् फलमस्ति प्रतिशिषति इति रूपसिद्धिः। अतः इदानीं यत् तृतीयं लक्षणम् अस्माभिः स्वीकृतं स्वासमभिव्याहृतवर्णोच्चारण सौकर्यमात्रार्थकत्वम् उच्चारणार्थत्वं तच्च लक्षणम् अत्र न गच्छति। अतः क्लेशः नास्ति। इदानीं पुनः कश्चिद् आक्षिपति, इदं यत् तृतीयं लक्षणं स्वीकृतम् एतत् लक्षण स्वीक्रियमाणे तत्र ईदूतौ च सप्तम्यर्थे इति प्रगृह्यम् इति सूत्रे ईदूतौ इत्यत्रापि तकारः उच्चारणार्थः आपतति। तदा उच्यते न असौ तकारः उच्चारणार्थः। कुतः? लक्षणं कीदृशं स्वीकृतमस्ति? सौकर्यमात्रार्थकत्वं यस्मिन् अस्ति। अतः ईदूतौ च इत्यत्र ईकारस्य ऊकारस्य सौकर्यमात्रार्थकत्वं तकारे नास्ति। तत्र असन्देह निवृत्ति अन्यदपि फलमस्ति तकारस्य। अतः तत्र उच्चारणार्थत्वं नास्ति। अर्थात् असन्देह निवृत्त्यर्थं तत्र तकारः स्वीकृतः वर्तते। यदि च तकारः तत्र न स्यात् तर्हि सन्धीत्यादिकं स्यात्। यदि च ईकार ऊकारयोः सूत्रे तपरकरणाभावे तत्र तपरकरणं फलमित्यपि वक्तुं न शक्यते। यतो हि दीर्घ ईकारः दीर्घ ऊकारः अनणत्वात् तत्र भिन्नकालानां ग्रहणमेव न प्राप्नोति। अणुदित्सवर्णस्य च प्रत्ययः इति सूत्रस्य तत्र न प्रवृत्तिः। कुतः? अनणत्वात्। अक्षरसमाम्नाय उपदिष्टानां वर्णानामेव तत्सूत्रस्य प्रवृत्तिः। अत्र तु दीर्घ ईकारः दीर्घ ऊकारः, अतः तत्र अणुदित्सवर्णस्य च प्रत्ययः इति सूत्रस्य प्रवृत्तिर्न भवति। तस्मात् तकारः तपरकरणार्थः इति वक्तुं न शक्यते। अतः स्वसमकालस्यैव बोधः भवति, पृथक्कालस्य बोधः एव न भवति। अतः तपरकरणं किमर्थम्? असन्देह निवृत्त्यर्थं। यदि तपरकरणं न स्यात् तर्हि इकार उकारयोः सन्धिः स्यात्। सन्धौ सत्यां खलु क्लेशः। अत्र ह्रस्व ईकारः दीर्घ ऊकारो वा ह्रस्व ऊकारः दीर्घ ऊकारा वा इति तत्र संशयः स्यात्। तत् संशयम् अपाकर्तुमेव तकारः योजितः। यदि च विचार्यतां, यदि च तस्मिन् सूत्रे
उपदिष्टौ ईकार ऊकारौ निपातत्वेन स्वीक्रियेत तर्हि तत्र प्रकृतिभावसन्धिना सन्धिरेव न भविष्यति। तदानीं तु तत्र यत् तकारः वर्तते स च तकारः अवश्यम् उच्चारणार्थः इत्येव स्वीकर्तव्यं भवति। अतः अत्र तृतीयलक्षण स्वीक्रियमाणे न कश्चित् क्लेशः, अयमपि तकारः उच्चारणार्थः एव इति एतावत् आगतम्। किन्तु इदानीं काचन भिन्ना एका समस्या समायाति। इदानीं पश्यन्तु, तृतीयं यद् लक्षणम् अस्माभिः स्वीकृतमस्ति श्वासमभिव्याहृतवर्णोच्चारणसौकर्यमात्रार्थकत्वं, तद् लक्षण स्वीक्रियमाणे काचित् आपत्तिरस्ति। का आपत्ति इति चेत् हकारादिष्वकारः उच्चारणार्थः इति प्रतिज्ञा अस्माकम् अस्ति। इदानीं पश्यन्तु, ककारः चकारः मकारः इत्यादौ सर्वत्रापि अकारान्तस्य समुदायस्यैव ककारादिबोधकता अस्ति। अर्थात् ककारः इति कथनेन अकारान्तसमुदायविशिष्टस्यैव कादीनां बोधकता अस्ति। तथा च लोके अपि तथैव दृश्यते खलु। लोके यदि क ख ग घ इति वयं ब्रूमः तदानीम् अकारविशिष्टा एव क इत्यस्य बोधः भवति। एवं च हैवर् इत्यादिषु सूत्रेष्वपि अकारान्तस्य हकारादिबोधकत्वेन तत्र विद्यमानस्य अकारस्य उक्तरूपं यद् लक्षणं तस्मिन् लक्षणे अस्य अकारस्य प्रवेशः न भवति। कुत इति चेत् सौकर्यमात्रार्थकत्वम् इदानीम् अस्य अकारस्य नास्ति। हैवर् इत्यादौ प्रविष्टः यः अकारः स च अकारः इदानीं सौकर्यमात्रार्थकः नास्ति, अपि तु व्यञ्जनस्य बोधे प्रविष्टः अस्ति। कुतः? ककारः इति कथनेन अकारान्तसमुदायस्यैव कादिबोधकता अस्ति। एवं च हकारादिष्व अकार उच्चारणार्थः इति यत् प्रतिज्ञावचनमस्ति तत् प्रतिज्ञावचनस्य इदानीं हानिः जायते। तस्मात् उच्चारणार्थत्वं कीदृशम् अङ्गीकर्तव्यम् इति आपतति। एतत् सर्वं मनसि निधाय ग्रन्थकारः महावैयाकरण दीनबन्धु झा महाभागः लिखति चतुर्थम् उच्चारणार्थत्वस्य लक्षणम्। यस्य वर्णस्य सत्वे असत्वे वा फले न कश्चित् विशेषः तत्त्वम् उच्चारणार्थत्वम्। अर्थात् यस्य वर्णस्य भावे अभावे वा फले कश्चित् विशेषः न भवति सः वर्णः उच्चारणार्थः इत्युच्यते। इदानीं पश्यन्तु, हैवर् इत्यादौ अकारस्य असत्वेपि हकारादि व्यञ्जनमात्रतः अपि हकारादीनां बोधकत्वसम्भवेन तत्र तस्य अकारस्य सत्वेपि हकारादेः व्यञ्जनस्य बोधः भवत्येव। तस्मात् एतस्य अकारस्य सत्वे असत्वे वा बोधे कश्चन विशेषः न भवति। तस्मात् अयम् अकारः उच्चारणार्थः इति भवति। पूर्वोक्त लक्षण स्वीकारे तु अत्र तस्य लक्षणस्य अव्याप्ति भवति। अव्याप्ति इति कृत्वा एतत् चतुर्थं लक्षणं स्वीकृतं। यस्य वर्णस्य सत्वे असत्वे वा फले न कश्चित् विशेषः तत्त्वम् उच्चारणार्थत्वम् इति। एवं च औतस्तकारो अपि अनेन लक्षणेन गृहीतं भवति। कथम् इति चेत् यस्य वर्णस्य सत्वे असत्वे वा बोधे न विशेषः। इदानीम् औतः इत्यत्र तकारस्य सत्वे अपि तकार व्यञ्जनस्य बोधः भवति, तद् अभावेपि अर्थात् तकारस्य इत संज्ञा लोपाभ्यां यदा अपहारो भवति तदा तकारमात्रस्य व्यञ्जनस्य बोधः भवति। तत् सत्वेपि तकारमात्रस्य
एव बोधा भवति। अर्थात औतस्तकारः उच्चारणार्थः। कुतः इति चेत् तस्य सत्वेपि औकारस्यैव बोधा भवति। तस्य इत्संज्ञा लोपाभ्याम अपहारः यदा जायते तदानीमपि तत्र स्वरस्य औकारस्य एव बोधा भवति। अतः औतस्तकारः उच्चारणार्थः इति स्पष्टं भवति। इदानीमत्र कश्चन आक्षेपः कर्तुं शक्यते। अयि भोः, यथा तव्यत्तव्यानियरः इत्यस्मिन् सूत्रे तव्यत् धातोः प्रत्ययः क्रियते, तत्र तकारः किमर्थं तदा सिद्धान्तकौमुदीकृता मूले प्रोक्तं तकाररेफौ स्वरार्थौ इति। अर्थात अनियर प्रत्यय रेफः स्वरार्थः, तव्यत् प्रत्यय तकारः स्वरार्थः। कः स्वरः भवति इति चेत् तित् स्वरितम् इति सूत्रेण तित् प्रत्ययस्य आदिस्वरः स्वरित धर्म विशिष्टः भवति। एवं च औतः इत्यत्रापि यः तकारः स तकारः किमर्थमस्ति इति चेत् स्वरित धर्म विशेष लाभार्थः अयं तकारः। तित् स्वरितम् इत्यनेन सूत्रेण तत्र स्वरितस्वरः भवतु एतदर्थं तत्र तकारः अस्ति। कथं भवद्भिः उच्यते तस्य अभावे न कश्चिद् विशेषः, तस्य भावे अयमेव विशेषः। यत् तित्स्वरितम् इति सूत्रेण स्वरः तत्र प्रवर्तते। अर्थात यदा द्यौ इत्यस्य सिद्धिर्भवति तदा औकारः स्वरित धर्म विशिष्टः भवति। एतत् फलमस्ति। अतः बोधे वैलक्षण्यमस्ति। तस्मात् औतस्तकारः उच्चारणार्थः इति वक्तुं न शक्यते इति चेत् न। एतादृशः अत्र आक्षेपः कर्तुं न शक्यते। कुतः न कर्तुं शक्यते इति चेत् भगवता भाष्यकारेण तित्स्वरितम् इति सूत्रस्य प्रपञ्चावसरे तित् प्रत्ययग्रहणं कर्तव्यम् इत्युक्तं। किरति गिरति तत्र रीत् इत् धातोः इत्यनेन विधीयमानः इत् आदेशः स्वरित धर्म विशिष्टः मा भूत्। एतदर्थं किमुक्तं? तित् प्रत्ययग्रहणं कर्तव्यम्। अर्थात तित् स्वरितम् इति सूत्रस्य प्रवृत्तिः तत्रैव भवति यत्र प्रत्ययः तित् भवति। यत्र तु प्रत्ययः न तित् भवति तत्र तु तित् स्वरितम् इति सूत्रस्य प्रवृत्तिः न भवति। एवं च दिव औत् इत्यत्र औत् न प्रत्ययः अपितु अयम् आदेशः। तस्मात् तस्य सत्वे असत्वे न कश्चिद् विशेषः। तस्माद् अयं तकारः उच्चारणार्थः इति। एवं च एतावत् अस्माकं चतुर्थं यद् लक्षणम् अस्ति तद् लक्षणं सुस्थिरं भवति। तत् स्वीक्रियमाणे कुत्रापि काचित् अनुपपत्तिः नास्ति। ईदूतौ च सप्तम्यर्थे तत्रापि तकारः उच्चारणार्थः। यतो हि तत् सत्वे असत्वे वा बोधे न कश्चिद् विशेषः। तस्मात् असौ तकारः अपि उच्चारणार्थः एव। इदानीं सु औजस् अम औष्यस् इत्यादिषु ये अनुबन्धाः योजिताः ते किम् उच्चारणार्थाः उत न इति प्रश्नः समुदेति। सु इत्यत्र उकारः उच्चारणार्थः उत न इति प्रश्ने सति समाधानं स्वौजस्मौट् इत्यादिषु सूत्रेषु ये अनुबन्धाः ते तु विशेषणार्थाः। तेषाम् उच्चारणार्थत्वं नास्ति। यथा सुप्रत्यय उकारः स विशेषणार्थः। कुत्र विशेषणं भवति इति चेत् अर्वणस्त्रीसावनयः इत्यस्मिन् सूत्रे अर्वन् इत्यस्य त्रि इत्यादेशः भवति सु भिन्ने प्रत्यये परे इति। यदि च अत्र उकारः न उपदिष्टः स्यात्, अनुबन्धः न स्यात्, तर्हि असौ इत्यत्र सु इत्यस्य ग्रहणं न स्यात्। तस्मात् इष्टरूपस्य सिद्धिः न स्यात् इति। एतावत् पर्यन्तम् अस्माभिः किं ज्ञातं? यस्य वर्णस्य सत्वे असत्वे वा
फले न कश्चिद् विशेषः सा उच्चारणार्थः। सु इत्यत्र उकारस्य सत्वे असौ इत्यस्य ग्रहणं ज्ञानं बोधः भवति, तस्मात् अत्र विशेषः फले अस्ति इति कृत्वा अयम् उकारः न उच्चारणार्थः इति।